अथ पर्जन्यशान्तिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीगणेशाय नमः ॐ समीचीनामासि प्राचीदित्तस्यास्तेऽग्निरधिपतिरसितो रक्षितायश्चाधिपतिर्यश्च गोप्ता ताभ्यां नमस्तौ नो मृडयतान्ते यन्विष्णो यश्च नो द्वेष्टितं वाञ्जं भेदधनाभ्योजस्विनी नामासि दक्षिणादिक्तस्यास्त इन्द्रोऽधिपतिः पृदाकुः प्राचीनामासि प्रतीचीदिक्तस्यास्ते सोमोऽधिपतिस्वजोऽस्थावानामास्युदीचीदिक्तस्यास्ते वरुणोऽधिपतिस्थिरश्च राजिरधिपति अधिपत्नीनामासि बृहतीदिक्तस्यास्ते बृहस्पतिरधिपतिश्वित्रो वशिनीनामासीयन्दिक्तस्यास्ते यमोऽधिपतिः कल्माषग्रीवो रक्षितायश्चाधिपतिर्यश्च गोप्ता ताभ्यां नमस्तौ नो मृडयतान्ते यन्विष्णो यश्च नो द्वेष्टितं वाञ्जं भेदधां येता वै देवता अग्निञ्चितं रक्षन्ति ताभ्यो यदाहुतीर्नजुहुजादध्वर्युञ्च यजमानं च ध्यायेजुर्यदेवता यतेता आहुतीर्जुहोति भागधेयेनैवैनाञ्छमयति नात्तिमार्च्छत्यध्वर्युर्न यजमानो हेतयो नामस्थतेषां वः पुरो गृहा अग्निर्वैषवत्सलिलो निलिम्पा नामस्थतेषां वो दक्षिणा गृहाः पितरो व इषवत्सकरो वज्रिणो नमः नामस्थतेषां वः पश्चाद्गृहास्वप्नो व इषवो गह्वरो वस्थावानो नामस्थतेषां व उत्तराद्गृहा आपो व इषवः समुद्रोऽधिपतयो नामस्थतेषां व उपरि गृहा वर्षं व इषवो वस्मान् क्रव्या नामस्थपार्थिवास्तेषां व इह गृहा अन्नं व इषवो निमिषो वात नामन्तेभ्यो वो नमस्ते नो मृडयत तेयं विष्णो यश्च नो द्वेष्टितं वोजं भेदधामि हुतातो वा अन्ये देवा अहुतातोऽन्ये तानग्निचिदेवोभयान् प्रीणाति दद्धामधुमिश्रेणैता आहुतेर्जुहोति भागधेयेनैवैनान् प्रीणात्यथो खल्वाहुरिष्टका वै देवा अहुतान इत्यनुपरिक्रामञ्जुहोत्यपरिवर्गमे वैनान् प्रीणातीमगोस्तनमूर्जस्वन् ऊर्जस्वन्तन्धयापां प्रप्यातमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व मधुमन्तमूर्वसमुद्रियगुं सदनमाविशस्व यो वा अग्निं प्रयुज्य न विमुञ्चति यथाश्वो युक्तो विमुच्यमानः क्षुध्यन्पराभवत्येवमस्याग्निः पराभवति तं पराभवन्तं यजमानो
यजमानो नुपरा भवति सोऽग्निं चित्वा रूक्षो भवति मगुंस्तनमूर्जस्वन्तं दया पामित्याज्यस्य पूर्णागुंसृजं जुहोत्येष वा अग्नेर्विमोको विमुच्यैवास्मा अन्नमपि दधाति तस्मादाहुर्यश्चैवं वेदयश्च न सुधायगुं हवै वाजी सुहितो दधातीत्यग्निर्वाववाजी तमेव तत्प्रीणाति स एनं प्रीतः प्रीणाति वसीयान् भवति ॐ हिरण्यवर्णाश्रुचयः पापकायासु जातः कश्यपो यास्विन्द्रः अग्निञ्जा गर्भं दधिरे विरूपास्तानापश्यपुंस्यो न भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यादृते अवपश्यन् जनानाम् मधुश्च्युतः शुचयो याः पापकास्तान आपश्यपुंस्यो न भवन्तु यासां देवा दिविकृण्वन्ति भक्षं या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यपुंस्यो न भवन्तु शिवेन माचक्षुषा पश्यतापशिवया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्निमूरप्सुषदो हुवे ओम इवर्चो बलमोजो निधत्त यददः सम्प्रयतीरहावनद हावनदता हते तस्मादा नद्यो नामस्थता वो नामानि सिन्धवः यत्प्रेषिता वरुणेन ताश्चीभगुंसमवल्गता तदा आप्नोदिन्द्रो वो यतीस्तस्मादापो अनुस्थन अपकामपुंस्यन्दमाना अवीवरतवो हि कम् इन्द्रो वश्यक्तिभिर्देवीस्तस्माद्वार्णामवोहितम् एको देवो अप्यतिष्ठच्छन्दमाना यथा वशम् उदानिषुर्महीरिति तस्मादुदकमुच्यते उदानिषुर्महीरिति तस्मादुदकमुच्यते तस्मादुदकमुच्यते आपो भद्राधृतमिदापासुरग्निशोमौ बिभ्रत्याप इत्ताः तीव्रो रसो मधुवृचामरङ्गम आमा प्राणेन सह वर्चसागन् आदित्पश्याम्युतमा शृणोम्यामाघोषो गच्छति गच्छति वाङ् न आसाम् मन्येभे जानो अमृतस्य दर्हि हिरण्यवर्णा अतृपं यदा वः आपोहिष्ठामयो भुवस्तानऊर्जे दधातन महिरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मारङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयथा च नः दिविश्रयस्वान्तरिक्षे यतस्वपृथिव्यासम्भवब्रह्मवर्चसमसि ब्रह्मवर्चसा जत्वा ॐ अपाङ्ग्रहान् गृह्णात्येतद्
वावराजसो यञ्जते ते ग्रहास्तवो अग्निं वरुणसवो राजसो यमग्निसवश्चित्यस्ताभ्यामेव सूयतेऽथो उभावेव लोकावभिजयति यश्च राजसूयेने जानस्य यश्चाग्निचितापो भवन्त्यापोमा अग्नेर्भ्रातृव्यायदपोऽग्नेरधस्तादुपद उपदधाति भ्रातृव्याभिभूत्यै भवत्यात्मनापरास्य भ्रातृव्यो भवत्यमृतम् वा आपस्तस्मादद्भिरवतान्तमभिषिञ्चन्ति नार्तिमार्च्छति सर्वमायुरेति यस्यैता उपधीयन्ते य उचैना एवं वेदान्नं वा आपः पशव आपोऽन्नं पशवोऽन्नादः पशुमान् भवति यस्यैता उपधीयन्ते य उचैना एवं वेदद्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सरेणैवास्मान्नमवरुन्धे पात्राणि भवन्ति पात्रे वा अन्नमद्यते तयोन्येवान्नमवरुन्ध आद्वादशात् पुरुषादन्नमत्यर्थो पात्रान्न छिद्यते यस्यैता उपधीयन्ते य उचैना एवं वेदकुम्भाश्च कुम्भीश्च मिथुनानि कुम्भीश्च मिथुनानि भवन्ति मिथुनस्य प्रजात्यै प्रजया पशुभिर्मिथुनैर्जायते यस्यैता उपधीयन्ते य उचैना एवं वेदशुग्वा अग्निस्सोऽध्वर्युञ्यजमानं प्रजाश्चुचार्पयति यदप उपदधाति शुचमेवास्य शमयति नार्तिमार्च्छत्यध्वर्युर्न यजमानः शाम्यन्ति प्रजा यत्रैता उपधीयन्ते पां वा एतानि हृदयानि यदेता आपो यदेता अप उपदधाति दिव्याभिरेवैनागुं दिव्याभिरेवैनाः सगुं सृजति वरुषुकः पर्जन्यो भवति ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ वरुणार्पितमस्तु कृष्णार्पणमस्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी भूमोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भयाः हरिः ॐ तत्सत्